अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते। तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। अन्ये तु एवम् अजानन्तः श्रुत्वा अन्येभ्यः उपासते। ते अपि च अतितरन्ति एव मृत्युं श्रुतिपरायणाः। अन्ये त्वेवमजानन्तः। अन्ये त्वेवमजायन्तः। श्रुत्वान्येभ्यः उपासते। श्रुत्वान्येभ्य उपासते। तेऽपि चातितरन्त्येव। तेऽपि चातितरन्त्येव। मृत्युं श्रुतिपरायणाः। मृत्युं श्रुतिपरायणाः। अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते। अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते। तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते। तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः। अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते। तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः।